अथ श्रीसत्यनाथतीर्थस्तुतिसङ्ग्रहः। तं सत्यनाथं जनगीतगाथं सल्लोकनाथं जितवादियूथं वन्देऽभिवन्द्यं दययैव सौवान् अपीपलन्नो हि चिराययोलम्। विष्ण्वङ्घ्रिनिष्ठादिगुणैरुदारः कुवादिगर्वापहरेति धीरः स सत्यनाथो गुरुराड्विमारः पुनातु नो दिक्कृतकीर्तिसारः। जयति जगति योऽस्मिन् सत्यनाथाभिधानः स्वगुरुचरणकञ्जात्यादरः पूज्यपादः। भवतु भवतु तस्मै सन्ततं सम्प्रणामः स्वजनसुगतिदात्रे निष्टपुञ्जापहर्त्रे। लसतु लसतु चित्तव्योम्निहार्दं तमोलं हरतु हरतु नित्यं सत्यनाथाख्यहंसः। दिशतु दिशतु शास्त्रार्थप्रकाशेन सौख्यं जयतु जयतु लोकस्तुत्यसञ्चारकृत्यः। राजा शान्तिगुणे हरस्मरजये धैर्ये धरः सागरः गाम्भीर्ये हनुमान् रघूत्तममहादास्ये क्षमायां क्षमा। सुग्रीवोऽखिलशासने वितरणे कर्णः सहस्राननो व्याख्याने तरणिर्द्युताववतु नः श्रीसत्यनाथो गुरुः। व्यजयत सकलार्थः सत्यनाथेन्द्रतीर्थः सकलकृतिसमर्थः पालितस्वीयसार्थः। विदलितकुमतार्थः साधितस्वागमार्थः चरितसकलतीर्थः सेवितानन्दतीर्थः। यद्रेणुं शिरसा कलय्य विबुधान् प्रत्यर्थिनो मूकयति अज्ञोऽप्याशु सदस्सु मन्दधिषणान् वाचालयत्याश्रितान्। भक्ताभीष्टफलप्रदाननिपुणा यत्संस्मृतिः सर्वदा सेवे श्रीचरणाम्बुजे शिव शिवे ते सत्यनाथाधिपाः। विदारितकुतार्किकः प्रबलशाक्तवन्यानलः पराकृतशिवागमः कुमतिमायि शैलाशनिः। तदन्यमतपद्मिनीवनविहारशुण्डालकः सदार्चितरघूत्तमो जयति सत्यनाथो गुरुः। सत्यनाथगुरून्यामि सत्यनाथार्चकान् सदा सत्यनाथग्रन्थकर्तॄन् सत्यनाथपदाश्रयान्। सत्यनाथगुरून् वन्दे सत्याभिनवसंस्तुतान् सत्यनिध्यर्पितप्राणान् सत्यशास्त्रविचक्षणान्। सत्यनाथकृपापात्रसत्याभिनवरक्षकान् सत्यनाथगुरून् सेवे सत्येश्वरपदार्चकान्। सत्यनाथगुरुः पातु यो धीरो नवचन्द्रिकां नवामृतगदातीर्थताण्डवानि व्यचीक्लृपत्। समीरसमयं वक्तुं यस्तु लोके विचक्षणः तं वन्दे सत्यनाथाख्यं वीरचोळपुरस्थितम्। इति श्रीसत्यनाथतीर्थस्तुतिसङ्ग्रहः भारतीरमणमुख्यप्राणान्तर्गत श्रीकृष्णार्पणमस्तु।